प्रधानमंत्री नरेंद्र मोदी अद्य उत्तराखंड राजस्थान इति राज्यद्वये निर्वाचन प्रचारं समाचरेत्। ऋषिकेश करौली धौलपुरेषु अपि प्रधानमंत्री कुर्यात् मार्ग प्रचारादिकम्। ऐषमः लोकसभा निर्वाचन प्रचारमालक्ष्य अमित शाह मध्यप्रदेश महाराष्ट्रयोः जनसभा समाचरेत्। राजस्थान राज्यस्य बीकानेर जोधपुर स्थलयोः राहुल गान्धी कुर्यात् निर्वाचन प्रचारम्। तत्रैव विपक्षी दलानि अपि निर्वाचनाभियाने सन्ति सवेगं संलग्नानि। भाजपा इत्येतस्य दलस्य अध्यक्षः जेपी नड्डा सिक्किम विधानसभासनाय गैंगटॉक स्थले प्रकाशयेत् घोषणापत्रम्। सममेव पोर्ट ब्लेयर इति स्थले अपि असौ मार्ग प्रचारं कुर्यात्। संयुक्त राज्य अमेरिका देशस्य पूर्व राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतं विरुध्य प्रचालयिष्यते आपराधिकाभियोगः। एप्रिल मासस्य 15 दिनाङ्कतः समारप्स्यते प्रकरणे वादश्रवणम्। देशे आचर्यमाणमस्ति अद्य ईद उल फितर इति पर्व। मस्जिद इत्येतेषु स्थलेषु एतदवसरीयः नमाज विशेषः अस्ति श्रद्धया अभ्यर्प्यमाणः। राष्ट्रपति प्रधानमन्त्रिभ्यां प्रदत्ताः सन्ति विशिष्टाः शुभकामनाः। अथ आईपीएल इत्येतस्यां प्रथित क्रिकेट क्रीडा प्रतियोगितायाम् अद्य मुम्बै इंडियन्स रॉयल चैलेंजर्स बेंगलोर इत्येतयोः दलयोः मध्ये स्यात् संघट्टः। ह्यः क्रीडिते रोमाञ्चपूर्णे द्वन्द्वे तावत् राजस्थान रॉयल्स इत्येतत् दलं गुजरात टाइटन्स दलविरुद्धम् अभवत् पराजितम्। अभिवादने अहमस्मै नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। लोकसभा निर्वाचनम् उद्दिश्य सर्वेषाम् अपि राजनीतिकदलानां नेतारः यथाशक्ति प्रचारे संलग्नाः सन्ति। भाजपा इति दलस्य वरिष्ठ प्रचारकः अथ प्रधानमन्त्री नरेंद्र मोदी राष्ट्रिय जनतान्त्रिक संयुति दलीय प्रत्याशिनां समर्थने अनुक्रमं प्रचारं समाचरति। एतस्मिन् क्रमे प्रधानमन्त्री नरेंद्र मोदी अद्य उत्तराखण्ड राजस्थान इति राज्यद्वये जनसभाः समाचरेत्। सर्वादौ प्रधानमन्त्री उत्तराखण्डस्य ऋषिकेश स्थले निर्वाचन प्रचारं कुर्यात्। ततः अनन्तरं च सः राजस्थानस्य धौलपुरं सम्प्राप्य करौली स्थले जनतायाः समर्थनाय जनसभां सम्बोधयेत्। दक्षिण भारते प्रधानमन्त्री नरेंद्र मोदी अनारतं नैर्वाचनपरां यात्रां कुर्वन् अस्ति। प्रधानमन्त्री नरेंद्र मोदी गतदिवसीयां द्वितीयां जनसभां तमिलनाडोः कोयम्बटूर स्थिते मेट्टुपलायम् इत्यत्र सम्बोधितवान्। अतो डीएमके कांग्रेस दले सनातन धर्मस्य अपमानाय भर्त्सितवान्। तेन उक्तं यत् तमिलनाडु राज्ये भगवतः श्रीरामात् सम्बद्धेषु स्थानेषु गमनस्य विरोधः भवति। एतत् मत्कृते नूनं दुःखास्पदमिति। प्रधानमन्त्रिणा उक्तं यत् नूतन संसद् भवने तमिलनाडु राज्यस्य संस्कृति सम्बद्धस्य पवित्रस्य सेनगोल इत्यस्य स्थापना भवति, परं डीएमके दलं तस्य बहिष्कारं करोति। प्रधानमन्त्रिणा देशविरोधार्थमपि दलमेतत् निर्भर्त्स्य भारतत्यागाय एव आक्षिप्तम्। डीएमके के एक बड़े नेता ने कुछ दिन पहले कहा कि ये चुनाव इसलिए है ताकि मोदी भारत छोड़ दे। मैं उन्हें और उनकी पार्टी को बताना चाहता हूं, जरा कान खोल करके सुन ले। ये चुनाव इसलिए है ताकि करप्शन भारत छोड़ दे। ये चुनाव इसलिए है ताकि परिवारवाद भारत छोड़ दे। ये चुनाव इसलिए है ताकि ड्रग्स भारत छोड़ दे। ये चुनाव इसलिए है ताकि हर वो व्यक्ति जो देश विरोधी डीएमके संरक्षण करती है वो भारत छोड़ दे।
इतः पूर्वं प्रधानमन्त्रिणा तमिलनाडुराज्यस्य वेल्लोरस्थले अपि एका जनसभा सम्बोधिता। एतस्मिन् अवधौ असौ कच्छतीवुद्वीपस्य वर्णनं कृतवान्। तस्य द्वीपस्य श्रीलङ्कादेशाय अर्पणस्य आरोपः तावत् कांग्रेसदले अस्ति। प्रधानमन्त्रिणा उक्तं यत् गतवर्षेषु तस्मिन् द्वीपे गमनेन तमिलनाडुराज्यस्य सहस्रशः धीवराः निगडिताः। सत्यमेतदस्ति यत् कच्छतीवुद्वीपम् एते श्रीलङ्कादेशार्थं दत्तवन्तः इति। ये लोग तमिलनाडु के लोगों को ये सच नहीं बताते कि कच्चा तीवू आइलैंड उन्होंने श्रीलंका को दे दिया और तमिलनाडु की जनता को अंधेरे में रखा था। एनडीए सरकार ऐसे मछुआरों को निरंतर रिहा कराकर वापस ला रही है। इतना ही नहीं, 5 मछुआरों को फांसी की सजा कर दी थी श्रीलंका ने। मैं उनको भी जिंदा वापस लौट के आया था। डीएमके कांग्रेस सिर्फ मछुआरों के ही नहीं बल्कि देश के भी गुनहगार है। लोकसभा निर्वाचनमालक्ष्य भारतीय जनता पार्टी इत्येतस्य दलस्य वरिष्ठप्रचारकः अतः केन्द्रप्रशासने गृहमन्त्री अमितशाहः अद्य मध्यप्रदेशस्य मण्डला खजुराहो इति स्थलद्वये स्वीयदलस्य समर्थने प्रचारं समाचरेत्। ततः परं महाराष्ट्रराज्यस्य नान्देडस्थले तदीया जनसभा समायोजिता स्यात्। अवधेयास्पदमेतत् यत् मध्यप्रदेशस्य महाकौशलक्षेत्रे स्थितं मण्डलाख्यं लोकसभासनम् अनेकदृष्ट्या महत्त्वपूर्णतां भजते। तत्रैव खजुराहो स्थितात् लोकसभासनात् भाजपेति दलस्य प्रदेशाध्यक्षः विष्णुदत्तः शर्मा प्रत्याशी अस्ति। एतदतिरिच्य प्रथमं तावत् अमितशाहः अद्य महाराष्ट्रे निर्वाचनप्रचारं समाचरेत्। पश्चिमबंगालराज्यस्य दक्षिण दिनाजपुर इत्यत्र जनसभां सम्बोधयन् केन्द्रीयः गृहमन्त्री अमितशाहः ह्यः तृणमूल कांग्रेस दलं वाग्भिः भृशं प्रहृतवान्। असौ उक्तवान् यत् पश्चिमबंगालराज्यस्य मुख्यमन्त्रिपदासेना ममता बनर्जी इत्यसौ आरोपिणः एव रक्षितुमिच्छति। हुआ था 22 में भूपति नगर में 3 लोग मारे गए। मुझे बताओ भाई, बम ब्लास्ट करने वालों को मजबूती से जेल की सलाखों के पीछे डालना चाहिए या नहीं डालना चाहिए? जरा जोर से बताओ, डालना चाहिए या नहीं डालना चाहिए? इसकी जांच हाई कोर्ट ने एनआईए को दी और ममता दीदी एनआईए पर केस रजिस्टर कर बम ब्लास्ट करने वालों को बचाना चाहती है। भाजपे इत्येतस्य दलस्य वरिष्ठप्रचारकः रक्षामन्त्री च राजनाथसिंहः भाजपा इत्येतस्य दलस्य प्रत्याशिनां समर्थने सततं प्रचारं समाचरति। अद्य तावत् राजनाथसिंहः मध्यप्रदेशस्य सतनानगरे निर्वाचनजनसभां सम्बोधयेत्। भाजपा इत्येतस्य दलस्य राष्ट्रीयः अध्यक्षः जेपी नड्डाः अद्य सिक्किम विधानसभासनाय गैंगटॉक स्थले घोषणापत्रं प्रकाशयेत्। सममेव जेपी नड्डाः पोर्ट ब्लेयर इति स्थले अपि मार्गप्रचारं कर्तुं सिद्धः स्यात्। भाजपादलीयः राष्ट्रीय अध्यक्षः जेपी नड्डा इत्यसौ ऐषमः अरुणाचल प्रदेश विधानसभा निर्वाचनार्थं स्वदलीयं घोषणापत्रं प्रकाशितवान्। एतस्मिन् कार्यक्रमे अरुणाचल प्रदेशस्य मुख्यमन्त्री पेमा खाण्डुः अपि उपस्थितः आसीत्। जेपी नड्डा इत्यसौ उक्तवान् यत् एतत् संकल्पपत्रं केवलं पत्रमात्रं न, प्रत्युत विकसितस्य अरुणाचल प्रदेशस्य संकल्पपत्रमात्रमस्ति इति। ये विकसित अरुणाचल प्रदेश का मैनिफेस्टो का संकल्प पत्र महज एक दस्तावेज नहीं है। इट इज नॉट मेयरली अ डॉक्यूमेंट, इट इज अ वेरी वेल डेलिबरेटेड डॉक्यूमेंट जिसमें डिटेल्स में सभी चीजों का डेलिबरेशन किया गया है और डेलिबरेशन करने के बाद what we are going to do for the people of Arunachal Pradesh to make it a developed Arunachal Pradesh in the next 5 years, इस बात को गहराई से रखने का प्रयास हुआ है। अरुणाचल प्रदेश में मैं सुबह 9:30 बजे चल करके आई एम हियर। कैन यू इमेजिन दिस 10 years back, 6 years back? Was it possible?
the national highway which I used, the market through which I came to this place. It is unbelievable, unbelievable. So it's a lot of positive changes which has taken. जम्मू काश्मीरस्य कठुआ इत्येतस्मिन् क्षेत्रे नैर्वाचनिकीं प्रचारयात्रां सम्बोधयन् उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः उक्तवान् यत् अधुना श्रीनगरस्थिते लालचौक इत्यत्र सुखमयं शान्तिमयं च वातावरणमस्ति इति। दिल्ली का लाल किला हो या श्रीनगर का लाल चौक, चारों ओर उत्साह है, उमंग है, क्योंकि यह क्षेत्र आज विकास की मुख्य धारा के साथ जुड़ा हुआ है। भाजपा इत्येतद्दलं लोकसभा निर्वाचनाय दशमसूचीं ख्यापितवत् यस्मिन् नवप्रत्याशिनां नामानि सन्ति। आसनसोल इत्यस्मात् आसनात् SS अहलुवालिया इत्यसौ प्रत्याशी अस्ति, यः शत्रुघ्न सिन्हा विरुद्धं निर्वाचने भागं भजेत। बलियासनात् पूर्व प्रधानमन्त्रिणः चन्द्रशेखरस्य पुत्रः नीरजशेखरः भाजपादलस्य प्रत्याशी भवेत्। तत्रैव कौशाम्बीतः भाजपादलेन विनोद सोनकरः स्वीयप्रत्याशित्वेन चितः अस्ति। गाजीपुरात् पारसनाथ रायः अथ च प्रयागराजतः रीता बहुगुणा जोशी इत्यस्याः स्थाने नीरज त्रिपाठी भाजपादलस्य प्रत्याशी भवेत्। फूलपुरात् प्रवीण पटेलः चण्डीगढस्थानात् लोकसभासनात् संजय टण्डनः च भाजपादलेन प्रत्याशिरूपेण चितोस्तः। केन्द्रीय मंत्री ओडिशा राज्यस्य सम्बलपुरात् भाजपादलस्य प्रत्याशी च धर्मेन्द्र प्रधानः सम्बलपुरस्य कोचिण्डास्थले मार्गप्रदर्शनयात्राम् अथ च एकां विशालजनसभां सम्बोधितवान्। अथ च धर्मेन्द्र प्रधानस्य विशालमार्गप्रदर्शनयात्रायां बृहाञ्जनसम्मर्दः उपस्थितः दृष्टिङ्गतः। मद्यनीतिगत भ्रष्टाचार प्रकरणे निगडितं गतेन दिल्ल्याः मुख्यमन्त्रिणा अरविन्द केजरीवालेन पुनरपि उच्चतमन्यायालयद्वारं खटखटायितम् अस्ति। केजरीवालस्य पक्षकारः अधिवक्ता अभिषेक मनुसिंघविः उच्चन्यायालयस्य निर्णयस्य विरुद्धं मुख्यन्यायाधीशाधीनायाः पीठिकायाः समक्षं स्वयाचिकां सम्प्रस्तुतवान्। ज्ञातव्यमस्ति यत् केजरीवालेन राउज एवेन्यू इत्याख्यात् न्यायालयात् पुनरपि आघातः एव प्राप्तः, यतः सम्प्रति सप्ताहे पञ्चवारं स्वाधिवक्त्रा सह मेलनवर्धनख्यापिका तदीया याचिका न्यायालयेन साक्षात् अस्वीकृता। साम्प्रतिकनियमानुसारं केजरीवालः सप्ताहे वारद्वयमेव स्वाधिवक्त्रा सह साक्षात् मेलितुं शक्नोति। IPL इति क्रिकेट क्रीडा प्रतियोगितायाम् अद्य मुम्बै इण्डियन्स् इति दलस्य रॉयल चैलेंजर्स बेंगलोर इत्येतद्दलेन समं सामुख्यं भवेत्। तावत् गतदिने क्रीडिते रोमाञ्चके द्वन्द्वे गुजरात टाइटन्स इत्येतेन दलेन राजस्थान रॉयल्स इति दलं क्रीडकत्रयसुरक्षा पुरस्सरं पराजितमासीत्। चैत्र नवरात्रस्य अद्य तृतीयं दिनमस्ति। नवरात्रस्य तृतीये हि दिने मातुः चन्द्रघण्टा इत्येतस्याः पूजायाः विशेषं महत्त्वमस्ति। नवस्वरूपेषु अन्यतमं मातुः दुर्गायाः चन्द्रघण्टा इति स्वरूपं परमशान्तिदायकं कल्याणकारकं च आमान्यते। राजधानीं दिल्लीं समेत्य देशस्य अनेकेषु बृहत्तमनगरेषु अद्य ईद उल फितर इति पर्व सोत्साहं परिपाल्यमानमस्ति। ईद इति पर्वविशेषः प्रसन्नतायाः भ्रातृत्वभावनायाः च पर्वत्वेन परिपाल्यते। एतस्मिन् दिने मुस्लिमधर्मावलम्बिनः प्रातः कालादेव ईद इति पर्वविशेषप्रार्थनां समाचरन्तः सन्ति। ततः अनन्तरं च परस्परम् आलिङ्गनपुरस्सरम् ईदपर्वणः शुभकामनाः यच्छन्ति। अवधेयास्पदमेतत् यत् चन्द्रदर्शने निर्भरम् एतत् पर्व जम्मूकश्मीरे, लद्दाखे अथ केरलराज्ये गतदिने एव परिपालितं गतमासीत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।